वराहस्तोत्रम्। ततः स राजा श्रीमुष्णे नित्यपुष्करिणी जले स्नात्वा सन्तर्प्य देवादीन् शुचिर्भूत्वा जितेन्द्रियः। पिप्पलद्रुममासाद्य गतसानपरिग्रहः तुष्टावजगतामीशं नारायणमनामयम्। राजा उवाच शुद्धस्फटिकसङ्काशं पूर्णचन्द्रनिभाननं कटिन्यस्तकरद्वन्द्वं श्रीमुष्णेशं नमाम्यहम्। स्रष्टारं सर्वलोकानां प्रेरकं सर्वदेहिनां पालकं पालनीयानां श्रीमुष्णेशं नमाम्यहम्। हर्तारं प्रलये काले रक्षकं मध्यवर्तिनां वैराग्यदं स्वभक्तानां श्रीमुष्णेशं नमाम्यहम्।